सेविता राहु केतु दोषहरा वायुलिंग नमो नमः। भगवान् श्रीकाళहस्ती भक्तकन्नप्प सेविता राहु केतु दोषहरा वायुलिंग नमो नमः। भगवान् श्रीकाళहस्ती भक्तकन्नप्प सेविता राहु केतु दोषहरा वायुलिंग नमो नमः। भगवान् श्रीकाళहस्ती भक्तकन्नप्प सेविता राहु केतु दोषहरा वायुलिंग नमो नमः। भगवान् श्रीकाళहस्ती भक्तकन्नप्प सेविता राहु केतु दोषहरा वायुलिंग नमो। ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। ओम ध्रुवन्ते राजावरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं देवीं वाचमजनकं तदेवाः तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूर्जन्दुहाना धेनुरुवागस्मा नुपसुष्टुदयितु अयं मुहूर्तः सुमुहूर्तो अस्तु। कैलासवासी भगवान् श्रीकाళहस्तीश्वर शिवः करोतु नित्यकल्याणं करुणावरुणालयः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। प्राणानायम्या ओं भूः ओं भुवः ओं शुभः ओं महः ओं जनः ओं तपः ओं सत्यं ओमापोज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुवरो ओं बों बों यजमानस्य उपात्ता समस्ता दुरितक्षयद्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते अद्य ब्रह्मणः तृतीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योः मध्यमप्रदेशे सुवर्णमुखर्याः प्राक्तटे सत्यव्रतमहाभास्करक्षेत्रे विज्ञानक्षेत्रे सद्योमुक्तिक्षेत्रे अखण्डबिल्वकारण्ये श्रीमद्दक्षिणकैलासे श्रीशिव आनन्दैक्यनिलये श्रीज्ञानप्रसूनाम्बा समेत श्रीकाళहस्तीश्वरस्वामिनः दिव्यचरणसन्निधौ समस्तदेवी देवता ब्राह्मण हरिहरसन्निधौ अस्मिन् वर्तमानेन व्यवहारिका चांद्रमाणेन प्रभवादि षष्टिसंवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे शुभवासरे शुभनक्षत्रे शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य बुधनकुलगोत्रोद्भवस्य हस्तानक्षत्रे कन्यारासौ जातस्य सुधाकरकिरण्बय्यानामधेयस्य सहकुटुम्बस्य सर्वेषां सङ्कल्पितानां सहकुटुम्बानां सबान्धवानां क्षेमस्थैर्य धैर्य वीर्य विजयभजाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं
ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఇష్టకామ్యార్థ ఫల సిద్ధ్యర్థం మనోవాంఛా ఫల సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య శుభ ఫలావాప్త్యర్థం యజమానస్య విద్యా ఉద్యోగ వ్యవసాయ వ్యాపారేషు అఖండ దిగ్విజయ ప్రాప్త్యర్థం యజమానస్య కళ్యాణ యోగ్యతా సిద్ధ్యర్థం యజమానస్య శరీర ఆరోగ్యతా సిద్ధ్యర్థం యజమానస్య అపమృత్యుదోష అకాల మృత్యుదోష పరిహారార్థం శ్రీ మృణానీ సహిత महामृत्युंजय स्वामी अभिषेक कर्म करिष्ये आरव निर्विघ्नेन परिसमाप्त्यर्थम श्री महागणाधिपति प्रार्थनं करिष्ये। ओम गणानां ता गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादनं श्रीमहागणाधिपतये नमः। कद्रुद्राज प्रचेरसे मीढिष्टमागतद्दिशे ओचे मशन्तमगोहृदे गौरी मिमागि सलिलानि तक्षज्ये कपदी द्विपदी सादिरुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमेभ्यो मन्न ज्ञानप्रसूनाम्बा समेत श्रीकालहस्तीश्वर स्वामिने नमो नमः।
भगवान् श्रीकाळहस्ति भक्